कंकालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनरचतां प्राणीनां प्राणरूपं ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणी भुवनधरं व्यापकं वायुरूपं कंकालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनरचतां प्राणीनां प्राणरूपं ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणी भुवनधरं व्यापकं वायुरूपं कंकालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनरचतां प्राणीनां प्राणरूपं ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणी भुवनधरं व्यापकं वायुरूपं कंकालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनरचतां प्राणीनां प्राणरूपं ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणी भुवनधरं व्यापकं वायुरूपम्।